श्रीमते रामानुजाय नमः। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधः द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुम् परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम् श्रुत्वा चैतत्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रकृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी
बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः श्रीमान् शत्रुनिबर्हणः श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः विपुलांसो महाबाहुः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः कम्बुग्रीवो महाहनुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो महोरस्को महेश्वासो महोरस्को महेश्वासो गूढजत्रुररिन्दमः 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 आजानुबाहुः सुशिराः आजानुबाहुः सुशिराः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः सुललाटः सुविक्रमः सुललाटः सुविक्रमः समः समविभक्ताङ्गः समः समविभक्ताङ्गः समः समविभक्ताङ्गः स्निग्धवर्णप्रतापवान् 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 पीनवक्षा विशालाक्षः पीनवक्षा विशालाक्षः पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभलक्षणः लक्ष्मीवान् शुभलक्षणः लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च धर्मज्ञः सत्यसन्धश्च धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः प्रजानां च हिते रतः प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः यशस्वी ज्ञानसम्पन्नः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् प्रजापतिसमश्रीमान् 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 धाता रिपुनिषूदनः धाता रिपुनिषूदनः धाता रिपुनिषूदनः रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञो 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 धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः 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 स्मृतिमान् प्रतिभानवान् स्मृतिमान् प्रतिभानवान् स्मृतिवान् प्रतिभानवान् सर्वलोकप्रियः साधुः सर्वलोकप्रियः साधुः सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः अदीनात्मा विचक्षणः अदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः सर्वदाभिगतः सद्भिः सर्वदाभिगतः सद्भिः समुद्रैव सिन्धुभिः समुद्रैव सिन्धुभिः समुद्रैव सिन्धुभिः आर्यः सर्वसमश्चैव आर्यः सर्वसमश्चैव आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः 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 स च सर्वगुणोपेतः स च सर्वगुणोपेतः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः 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 समुद्रैव गाम्भीर्ये समुद्रैव गाम्भीर्ये समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव धैर्येण हिमवानिव धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये विष्णुना सदृशो वीर्ये विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः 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 कालाग्निसदृशक्रोधे कालाग्निसदृशक्रोधे
कालाग्निसदृशक्रोधे क्षमया पृथिवी समः क्षमया पृथिवी समः क्षमया पृथिवी समः धनदेन समस्त्यागे धनदेन समस्त्यागे धनदेन समस्त्यागे सत्ये धर्म इवापरः सत्ये धर्म इवापरः सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्याथ कैकेयी पूर्वं दत्तवरा देवी वरमेण मयाचत विवासनं च रामस्य भरतस्याभिषेचनं ससत्यवचनाद् राजा धर्मपाशेन संयुतः विवासयामास सुतं रामं दशरथप्रियं स जगाम वनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणो अनुजगामः स्नेहात् विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयिता भ्रातुः सौभ्रात्रम् अनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमावधूः सीताप्यनुगता रामम्
सीताप्यनुगता रामं शशिनं रोहिणी यथा शशिनं रोहिणी यथा शशिनं रोहिणी यथा पौरैरनुगतो दूरं पौरैरनुगतो दूरं पौरैरनुगतो दूरं पित्रा दशरथेन च पित्रा दशरथेन च पित्रा दशरथेन च शृङ्गिबेरपुरे सूतं शृङ्गिबेरपुरे सूतं शृङ्गिबेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गङ्गाकूले व्यसर्जयत् गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा गुहमासाद्य धर्मात्मा गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं निषादाधिपतिं प्रियं निषादाधिपतिं प्रियं गुहेन सहितो रामः गुहेन सहितो रामः गुहेन सहितो रामः लक्ष्मणेन च सीतया लक्ष्मणेन च सीतया लक्ष्मणेन च सीतया देवनेन वनं गत्वा देवनेन वनं गत्वा देवनेन वनं गत्वा नदीस्तीर्त्वा बहूदकाः नदीस्तीर्त्वा बहूदकाः नदीस्तीर्त्वा बहूदकाः चित्रकूटमनुप्राप्य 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 भरद्वाजस्य शासनात् भरद्वाजस्य शासनात् भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रम्यमावसथं कृत्वा रम्यमावसथं कृत्वा रममाणा वने त्रयः रममाना वने त्रयः रममाना वने त्रयः देवगन्धर्वसङ्काशा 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 तत्र तेऽन्यवसन् सुखम् तत्र तेऽन्यवसन् सुखम् तत्र तेऽन्यवसन् सुखम् चित्रकूटं गते रामे चित्रकूटं गते रामे चित्रकूटं गते रामे पुत्रशोकातुरस्तथा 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 राजा दशरथस्वर्गम् राजा दशरथस्वर्गम् राजा दशरथस्वर्गम् जगाम विलपन् सुतम् जगाम विलपन् सुतम् जगाम विलपन् सुतम् मृते तु तस्मिन् भरतो मृते तु तस्मिन् भरतो मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः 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 नियुज्यमानो राज्याय नियुज्यमानो राज्याय नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः नैच्छद्राज्यं महाबलः नैच्छद्राज्यं महाबलः स जगाम वनं वीरो स जगाम वनं वीरो स जगाम वनं वीरो रामपादप्रसादकः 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 गत्वा तु सुमहात्मानं गत्वा तु स महात्मानं गत्वा तु सुमहात्मानं रामं सत्यपराक्रमं रामं सत्यपराक्रमं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामम् अयाचत् भ्रातरं रामम् अयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः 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 त्वमेव राजा धर्मज्ञ त्वमेव राजा धर्मज्ञ त्वमेव राजा धर्मज्ञ इति रामं वचोब्रवीत् इति रामं वचोब्रवीत् इति रामं वचोब्रवीत् रामोऽपि परमोदारः रामोऽपि परमोदारः रामोऽपि परमोदारः सुमुखः सुमहायशाः सुमुखः सुमहायशाः सुमुखः सुमहायशाः न चैच्छत्पितुरादेशात् न चैच्छत्पितुरादेशात् न चैच्छत्पितुरादेशात् राज्यं रामो महाबलः राज्यं रामो महाबलः राज्यं रामो महाबलः पादुके चास्य राज्याय पादुके चास्य राज्याय
पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः न्यासं दत्त्वा पुनः पुनः न्यासं दत्त्वा पुनः पुनः निवर्तयामास तदा निवर्तयामास तथा निवर्तयामास तथा भरतं भरदाग्रजः भरतं भरताग्रजः भरतं भरताग्रजः सकामम् अनवाप्यैव सकामम् अनवाप्यैव सकामम् अनवाप्यैव रामपादावुपस्पृशन् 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 नन्दिग्रामे अकरोद्राज्यम् नन्दिग्रामे अकरोद्राज्यम् नन्दिग्रामे अकरोद्राज्यम् रामागमनकाङ्क्षया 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 गदे तु भरते श्रीमान् गते तु भरते श्रीमान् गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः सत्यसन्धो जितेन्द्रियः सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य रामस्तु पुनरालक्ष्य रामस्तु पुनरालक्ष्य नागरस्य जनस्य च नागरस्य जनस्य च नागरस्य जनस्य च तत्रागमनमेकाग्रो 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 दण्डकान् प्रविवेशः दण्डकान् प्रविवेशः दण्डकान् प्रविवेशः प्रविश्यतु महारण्यम् प्रविश्यतु महारण्यम् प्रविश्यतु महारण्यम् रामो राजीवलोचनः रामो राजीवलोचनः रामो राजीवलोचनः विराधं राक्षसं हत्वा विराधं राक्षसं हत्वा विराधं राक्षसं हत्वा शरभङ्गं ददर्शः शरभङ्गं ददर्शः शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव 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 जग्राहैन्द्रं शरासनम् जग्राहैन्द्रं शरासनम् जग्राहैन्द्रं शरासनम् खड्गं च परमप्रीतः खड्गं च परमप्रीतः खड्गं च परमप्रीतः तूणीचाक्षयसायकौ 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 वसतस्तस्य रामस्य वसतस्तस्य रामस्य वसतस्तस्य रामस्य वने वनचरैः सह वने वनचरैः सह वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे ऋषयोऽभ्यागमन् सर्वे ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् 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 सतेषां प्रतिशुश्राव सतेषां प्रतिशुश्राव सतेषां प्रतिशुश्राव राक्षसानां तथा वने राक्षसानां तथा वने राक्षसानां तथा वने प्रतिज्ञातश्च रामेण प्रतिज्ञातश्च रामेण प्रतिज्ञातश्च रामेण वधः संयति रक्षसाम् वधः संयति रक्षसाम् वधः संयति रक्षसाम् ऋषीणाम् अग्निकल्पानाम् ऋषीणाम् अग्निकल्पानाम् ऋषीणाम् अग्निकल्पानाम् दण्डकारण्यवासिनाम् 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 तेन तत्रैव वसता तेन तत्रैव वसता तेन तत्रैव वसता जनस्थाननिवासिनी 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 निरूपिता शूर्पणखा विरूपिता शूर्पणखा विरूपिता शूर्पणखा राक्षसी कामरूपिणी राक्षसी कामरूपिणी राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् ततः शूर्पणखा वाक्यात्
ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् उद्युक्तान् सर्वराक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजगानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमानः सुबहुशो मारीचेन स रावणः